उत्कण्ठा कुण्ठकोलाहलजवविदिताजस्रसेवानुवृद्ध प्राज्ञात्मज्ञानधूतान्धतमससुमनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रघटनसघटात्कारसङ्घृष्यमाण प्रान्तप्राग्र्याङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधिप्रतिहतिविरह प्रापकाणाम् गुणानाम् अग्र्याणामर्पकाणाम् चिरमुदितचिदानन्दसन्दोहदानाम् एतेषामेष दोषप्रमुषितमनसाम् द्वेषिणाम् दूषकाणाम् दैत्यानामार्तिमन्धे तमसि विदधताम् संस्तवेनास्मि शक्तः। अस्याविष्कर्तुकामम् कलिमलकलुषेऽस्मिञ्जने ज्ञानमार्गम् वन्द्यम् चन्द्रेन्द्ररुद्रद्युमणि।